सिद्धकुञ्जिकास्तोत्रम् शिव उवाच शृणुदेमी प्रवश्यामि कुञ्जिकास्तोत्रमुत्तमम् एनमन्त्रप्रभावेन चण्डीजापशुभो भवेत् न ना कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न ना सुप्तं नापि ध्यानं च न न्यासो न च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम् मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विज्झे ॐ ग्लौं हूं क्लीं जूं स ज्वाले ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिणे नमस्ते मधुर्मर्दिनि नमः नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्बासुरगातिनि जागृतं हि महादेवी जपं सिद्धं कुरुष्व रूपाए, हृङ्कारी प्रतिपालिका क्लिङ्कारिकामरूपिणे बीजरूपे नमोऽस्तु ते चामुण्डाचण्डघाती च चा, ऐकारी वरदायिनी विच्चे चाभयदानित्यं नमस्ते मन्त्ररूपिणी दान्धिन्दुं जुर्जटे पत्नी वां वागदीश्वरी क्राङ्क्रीङ्क्रूङ्कालिकादेवी शां शिं शुं मे शुभं करु हुं हुं रूपिन्ने, जं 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 बनादिनी भ्रां ब्रूं भैरवी भद्रे भवान् ते नमो नमः अङ्कं चं टं तं पं यं शं विं ऐं हं क्षं दीजाग्रं दीजाग्रं त्रोटे दीप्तं कुरु कुरु स्वाहा पां पीं पुं पार्वती पार्वतीपूर्णा काङ्किं कुङ्के चरीतता सांसिं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितं रक्षपार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धरण्ये रोदनं यथा इति श्रीरुद्रमालये गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रं सम्पूर्णम् ॐ तत्सत् ॐ तत्सत्